ओं नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डं 12 सर्गः। अगस्त्यदर्शनम्। सप्रविश्याश्रमपदं लक्ष्मणो राघवानुजः अगस्त्यशिष्यमासाद्य वाक्यमेतदुवाचः। राजा दशरथो नाम ज्येष्ठस्तस्य सुतो बलिं रामः प्राप्तो मुनिं द्रष्टुं भार्यया सह सीतया। लक्ष्मणो नाम तस्याहं भ्राता त्ववरजोहितः अनुकूलश्च भक्तश्च। यदि ते श्रोत्रमागतः ते वयं वनमद्युग्रं प्रविष्टा पितृशासनात् द्रष्टुमिच्छामहे सर्वे भगवन्तं निवेद्यताम्। तस्य तद्वचनं श्रुत्वा लक्ष्मणस्य तपोधनः तदेत्युक्त्वाग्निशरणं प्रविवेश निवेदितुं सप्रविश्य मुनिश्रेष्ठं तपसा दुष्प्रदर्शनं कृताञ्जलिरुवाचेदं रामागमनमञ्जसा यथोक्तं लक्ष्मणेनैव शिष्योऽगस्त्यस्य सम्मतः। पुत्रौ दशरथस्येमौ रामो लक्ष्मण एव च प्रविष्टावाश्रमपदं सीतया सह भार्यया द्रष्टुं भवन्तमायातौ शुश्रूषार्थमरिन्दमौ। यदत्रानन्तरं तत्त्वम् आज्ञापयितुमर्हसि तदशिष्यादुपश्रित्य प्राप्तं रामं स लक्ष्मणं वैदेहीं च महाभागाम् इदं वचनमब्रवीत्। दिष्ट्या रामश्चिरस्याद्य द्रष्टुं मां समुपागतः मनसा काङ्क्षितं ह्यस्य मयाप्यागमनं प्रति गम्यतां सत्कृतो रामः सभार्यः सह लक्ष्मणः प्रवेश्यतां समीपं मे किं चासौ न प्रवेशितः। एवमुक्तस्तु मुनिना धर्मज्ञेन महात्मना अभिवाद्य प्रविशिष्यः ततेति नियताञ्जलिः। ततो निष्क्रम्य सम्भ्रान्तः शिष्यो लक्ष्मणमब्रवीत् क्वासौ रामो मुनिं द्रष्टुं ये तु प्रविशतु स्वयं। ततो गत्वाश्रमद्वारं शिष्येन सह लक्ष्मणः दर्शयामास काकुत्स्थं सीतां च जनकात्मजां। तं शिष्य प्रश्रितो वाक्यम् अगस्त्यवचनं ब्रुवन् प्रावेशयद्यदान्यायां सत्कारार्हं सुसत्कृतं प्रविवेश ततो रामः सीतया सह लक्ष्मणः प्रशान्तहरिणाकीर्णम् आश्रमं ह्यवलोकयन् स तत्र ब्रह्मणस्थानम् अग्नेस्थानं तथैव च विष्णोस्थानं महेन्द्रस्य स्थानं चैव विवस्वतः सोमस्थानं भगस्थानं स्थानं कौबेरमेव च धातुर्विधातुस्थाने च वायोस्थानं तथैव च नागराजस्य च स्थानम् अनन्तस्य महात्मनः स्थानं तथैव गायत्र्याः वसूनां स्थानमेव च स्थानं च पाशहस्तस्य वरुणस्य महात्मनः कार्तिकेयस्य च स्थानं धर्मस्थानं च पश्यति। ततः शिष्यै परिवृतः मुनिरव्यभिनिष्पतत् तं ददर्शाग्रतो रामः मुनीनां दीप्ततेजसाम् अब्रवीत् वचनं वीरः लक्ष्मणं लक्ष्मीवर्धनम्। एष लक्ष्मण निष्क्रामत्यगस्त्यो भगवान् ऋषिः औदार्येणावगच्छामि निदानं तपसामिमम्। एवमुक्त्वा महाबाहुः अगस्त्यं सूर्यवर्चसं जग्राह परमप्रीतः तस्य पादौ परन्तपः।
अभिवाद्य तु धर्मात्मा तस्थौ रामकृताञ्जलिः सीतया सह वैदेह्यां तदा रामः लक्ष्मणः प्रतिजग्राहकाकुस्थम् अर्चयित्वा सनोदकैः कुशलप्रश्नमुक्त्वा च ह्यास्यतामिति चाब्रवीत् अग्निं हुत्वा प्रदायार्घ्यम् अतिथीन् प्रतिपूज्य च वानप्रस्थेन धर्मेण स तेषां भोजनं दतं प्रथमं चोपविश्यात् धर्मज्ञो मुनिपुङ्गवः उवाच राममासीनं प्राञ्जलिं धर्मकोविदम् अग्निं हुत्वा प्रदायार्घ्यम् अतिथिं प्रतिपूजयेन् अन्यथा खलु काकुस्थ तपस्वी समुदाचरन् दुस्साक्षीव परे लोके स्वानि मांसानि भक्षयेन् राजा सर्वस्य लोकस्य धर्मचारी महारथः पूजनीयच्च मान्यच्च भवान् प्राप्तप्रियातिथिः एवमुक्त्वा फलैर्मूलैः पुष्पैरन्यैः च राघवं पूजयित्वा यथा कामं पुनरेव ततो ब्रवीत् इदं दिव्यं महच्चापं हेमरत्नविभूषितं वैष्णवं पुरुषव्याघ्रं निर्मितं विश्वकर्मणाम् अमोघसूर्यसङ्काशः ब्रह्मदत्तशरोत्तमः दत्तौ मम महेन्द्रेण तूणीशाक्षयसायकौ सम्पूर्णौ निशितैर्बाणैः ज्वलद्भिरिव पावकैः महारजतकोशोऽयम् असिर्हेमविभूषितः अनेन धनुषा राम हत्वा संख्ये महासुरान् आजहार श्रियं दीप्तां पुरा विष्णुर्दिवौकसम् तद्धनुस्तौ च तूणीरौ शरं खड्गं च मानद जयाय प्रतिगृह्णीष्व वज्रं वज्रधरो यताम् एवमुक्त्वा महातेजाः समस्तं तद्वरायुधं दत्त्वा रामाय भगवान् अगस्त्य पुनरब्रवीत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे अगस्त्यदर्शनं नाम 12 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।